सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयम् करुणालयम् नमामि भगवत्पादशङ्करम् लोकशङ्करम्। हरिः ओम्। श्रीमत् वेङ्कटेश्वरस्य चरणौ नमस्कृत्य अद्यतनीयाः विषयाः वर्तते दृष्टिकोणः। दृष्टिकोणः नाम अभिप्रायः इति केचन कथ्यन्ते। यथा वयम् एकां चलनचित्रं पश्यामः, तस्य एकम् अभिप्रायं प्रत्येकस्मिन् भवति। यथा सः वदति एतत् सम्यक् नास्ति रे चलनचित्रम्, अन्यद् वदति एतत् बहु सम्यक् अस्ति रे चलनचित्रं, पश्यतु। एष अनन्तरम् अन्ये सर्वे मधुरं न इच्छन्ति। एष वदति मधुरमहं न रोचते रे, अन्ये वदति मधुरं बहु सम्यक् अस्ति, मधुरं बहु रोचते मम। एषः एव अभिप्रायः अथवा दृष्टिकोणः इति। अद्य वयं विवाहस्य उपरि जनानां दृष्टिकोणः अथवा अभिप्रायः कथमस्ति इति अनेन श्लोकेन ज्ञास्यामः। कन्या वरयते रूपं माता वित्तं पिता श्रुतं बान्धवाः कुलमिच्छन्ति निष्ठानम् इतरे जनाः। पुनः कथयामि। कन्या वरयते रूपं माता वित्तं पिता श्रुतं बान्धवाः कुलमिच्छन्ति निष्ठानम् इतरे जनाः। यदा वयं विवाहे पश्यामश्चेत् तत्र कन्या या स्त्री तत्र भवति तस्य अग्रिम भर्तुः विषये चिन्तयति। किमिति? तस्य भर्ता सौन्दर्यवान् भवेत्, रूपवान् भवेत्, यदा शाहरुख खान् वत् भवेत् इति सा चिन्तयति। का कन्या। पुनः तस्य माता किं चिन्तयति? कन्यायाः माता तस्य जामातः इत्युक्ते कन्यायाः भर्तुः किं सः कथं भवेत्? सः तस्य पार्श्वे धनम् अधिकं भवेत्, यथा आङ्ग्लभाषां वदामः लग्ज़ुरी, ऐश्वर्यवान् भवेत्, धनयुक्तं भवेत्। वाह, तस्य पार्श्वे कार् अस्ति, कारयानम्, ऐश्वर्ययुक्तं गृहं सर्वमस्ति इति कन्यायाः मातुः चिन्तयति। पिता किं चिन्तयति? पिता जामातस्य विद्याविषये चिन्तयति। सः IAS वा APS वा नास्ति चेत् सः उन्नतस्थाने अस्ति वा, तस्य कीर्तिः कथमस्ति, तस्य गौरवः कथमस्ति, तस्य प्रतिष्ठा विषये कथमस्ति इति पिता चिन्तयति। कस्याः कन्यायाः पितुः चिन्तयति। अन्ये बान्धवाः किं चिन्तयति? कुलस्य विषये। सः उच्चकुलः वा, सः नीचकुलः वा, नास्ति चेत् सः ब्राह्मणः वा, क्षत्रियः वा, उच्चकुलः नीचकुलः इत्यस्मिन् विषये के चिन्तयन्ति? बान्धवाः चिन्तयन्ति। मिष्टान्नम् इतरे जनाः। मिष्टान्नं नाम सम्यक् भोजनम्। इतरे जनाः इत्युक्ते ये अन्ये मित्राणि आगच्छन्ति, ते विवाहस्य भोजनस्य विषये चिन्तयन्ति। वाह, सम्यक् आसीत् तस्य विवाहस्य भोजनम् इति मित्राणि चिन्तयन्ति। एतदेव अस्य श्लोकस्य अर्थः। एतदेव दृष्टिकोणः इति अथवा अभिप्रायः इति वयं ज्ञातवन्तः। अनेन श्लोकेन वयं किं
ज्ञास्यामः इत्युक्ते यत्किमपि वा भवतु अभिप्रायः भवतु तस्य तत्र उचितः कः अनुचितः कः इत्येव वयं गृह्णीमः। उचितविषयः वा अनुचितविषयः वा किमस्ति इति वयं स्वीकुर्मः। तदेव अस्य श्लोकस्य कथा। धन्यवादः।